नमस्कार. पंचममण्डलं पंचमः पाठः लोकरञ्जकं लोकनाट्यं भाषाभ्यासः। द्वितीयः प्रश्नः उचितं कारणं चित्वा वाक्यं पुनर्लिखत। प्रथमं वाक्यं संस्कृते लोकनाट्यस्य प्रयोजनं यतः संस्कृतं न केवलं विद्वद्धनं सा लोकभाषा अपि। द्वितीयं वाक्यं पेन्द्या भृङ्गाचार्यं प्रति गच्छति यतः पेन्द्या मुक्तां वशीकर्तुम् इच्छति। सामान्यजनैः नियतकर्माणि कर्तव्यानि यतः कर्मणा पूजितः ईश्वरः मुक्तिं दास्यति। तृतीयः प्रश्नः उचितं वाक्यांशं चित्वा वाक्यं पुनर्लिखत। नटः वदति भट्टिन्याः प्रकोपशमनार्थं लोकनाट्यं प्रयोक्तव्यम्। द्वितीयं वाक्यं भृङ्गाचार्यः कथयति मुक्तिप्राप्तये काषायवस्त्रपरिधानं भगवतः नामजपः च करणीयः। चतुर्थः प्रश्नः उचितं शब्दं चित्वा चतुष्कोणं पूरयत। लोकनाट्यस्य अपरं नामधेयं तमाशा। नटेभ्यः कलाज्ञानदाता गणराजः। या प्रश्नाचं उत्तर प्रथमा विभक्तीत लिहायचे आहे। पंचमः प्रश्नः पूर्णवाक्येन उत्तरं लिखत। प्रथमः प्रश्नः भट्टिनी केन सार्धं नाटकं नाटयितुं न इच्छति। भट्टिनी सूत्रधारेण सह सार्धं नाटकं नाटयितुं न इच्छति। सूत्रधारेण न चा न होतो। द्वितीयः प्रश्नः प्रीतिविषये किम् आवश्यकम्। प्रीतिविषये मनोमेलनं हृदयसमर्पणं च आवश्यकम्। तृतीयः प्रश्नः नटः केषां कृते गणराजं कलाज्ञानं प्रार्थयते। नटः वदद्भ्यः संस्कृतमाख्यानं वदद्भ्यः नटेभ्यः कलाज्ञानं गणराजं प्रार्थयते असं उत्तर दिलं तर आपल्याला दिलेल्या वाक्यामध्ये पाठ्यपुस्तकात दिलेल्या वाक्यामध्ये चतुर्थी विभक्ती आहे ते हे असं वाक्य आहे। प्रश्न विचारताना आपल्याला केशां कृते असं कृते अव्यय वापरून प्रश्न दिला आहे तेव्हा कृते अव्यय असल्यामुळे षष्ठी विभक्तीची अपेक्षा असते। म्हणून नटः संस्कृतमाख्यानं वदतां नटानां कृते गणराजं कलाज्ञानं प्रार्थयते असं उत्तर सुद्धा इथे योग्य ठरतं। वदत या वदधातूच्या शत्रंत रूपाचे वदताम अशी षष्ठीचे बहुवचन आणि नटानाम असे नट या शब्दाचे षष्ठीचे बहुवचन करावे लागेल। षष्ठः प्रश्नः वाक्यं पुनर्लिखित्वा सत्यम् उत असत्यम् इति लिखत। प्रथमं वाक्यं सूत्रधारस्य नाटकेषु वैविध्यं वर्तते असत्यं। द्वितीयं सुरवाणी अपि लोकभाषा एव सत्यं। तृतीयं नटः नाट्यप्रयोगार्थं गणराजं प्रार्थयते सत्यं। चतुर्थं मोक्षविषये बाह्योपचाराः आवश्यकाः असत्यं। पंचमं पेन्द्या 10 सुवर्णमुद्राः ददाति असत्यं। सप्तम
सप्तमः प्रश्नः रेखांकितं पदम् आधृत्य प्रश्ननिर्माणं कुरुत। प्रथमं वाक्यं ताः एव पर्युषिताः पुराणकथाः। प्रश्नः ताः एव कीदृश्यः पुराणकथाः। कीदृश्यः कीदृशी या दीर्घ इकारांत स्त्रीलिंगी शब्दाचे प्रथमेचे बहुवचन कीदृश्यः। दुसरा प्रश्न भट्टिन्याः प्रकोपशमनार्थं लोकनाट्यं प्रयोक्तव्यम्। कस्याः प्रकोपशमनार्थं लोकनाट्यं प्रयोक्तव्यम्। तृतीयं वाक्यं तदर्थं 5 सुवर्णमुद्राः दातव्याः। प्रश्नः तदर्थं कति सुवर्णमुद्राः दातव्याः। चतुर्थं वाक्यं मुक्ताप्राप्तये मार्गः भविष्यति। प्रश्नः किमर्थं मार्गः भविष्यति। किंवा हाच प्रश्न मुक्ताप्राप्तये प्राप्ती या स्त्रीलिंगी शब्दाची चतुर्थी विभक्ती असल्यामुळे किम सर्वनाम स्त्रीलिंगी चतुर्थीचे एक वचन वापरून विचारता येईल। कस्यै मार्गः भविष्यति। अष्टमः प्रश्नः सर्वनाम स्थानी नाम अथवा नाम स्थानी सर्वनाम प्रयुज्य वाक्यं पुनर्लिखत। प्रथमं वाक्यं भवतः नाटकेषु न नावीन्यम्। सूत्रधारस्य नाटकेषु न नावीन्यम्। द्वितीयं नटेभ्यः देहि कलाज्ञानम्। तेभ्यः देहि कलाज्ञानम्। तृतीयं हे बंधो वंचितोऽस्मि मुक्तया। हे बंधो वंचितोऽस्मि अनया। नवमः प्रश्नः विशेषण विशेषाणां मेलनं कुरुत। पर्युषिताः पुराणकथाः सुविहितानि रंगमंगलानि रसिकवरेभ्यः सुहृद्भ्यः। क्षुद्रः अर्थव्यवहारः दुष्पचैः नाटकैः। दशमः प्रश्नः संधितालिकां पूरयत। भट्टिन्याश्च भट्टिन्याः अधिक च भट्टिन्याः विसर्ग। द्वितीयम् इतस्तावत् इतः अधिक तावत् इतहाला इतःमध्ये विसर्ग आहे। एकादशतमः प्रश्नः पृथक्करणं कुरुत। क्रमेण योजयित्वा वाक्यानि पुनर्लिखत। प्रथमं रंगमंगलानां सुविधानं। नटस्य सहसा प्रवेशः। सूत्रधारो भूत्वा नटद्वारा लोकनाट्य प्रदर्शनस्य प्रारंभः। नटद्वारा गणराज प्रार्थना। द्वितीयं पेन्द्यानटयोः भृङ्गाचार्यं प्रति गमनम्। पेन्द्यानटद्वारा भृङ्गाचार्यस्य पादवन्दनम्। पेन्द्याद्वारा भृङ्गाचार्यस्य सुवर्णमुद्रा प्रदानं। भृङ्गाचार्यद्वारा नटाय मुक्तिमार्गस्य उपदेशनम्। जालरेखाचित्रं पूरयित। गणराजस्य विशेषणानि सकलनंदन किंवा आपण प्रथम एक उत्तर लिहूया। सकलनंदनः देवः सुरवरः सिद्धिबुद्धिरमणः। कलाज्ञानदाता असं सुद्धा आपण लिहू शकतो।